पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। श्री गुरुभ्यो नमः। श्री कृष्णाय परमात्मने नमः। श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अथ प्रथमोऽध्यायः अर्जुन विषादयोगः। अर्जुन विषादयोगः। श्लोक नंबर 41। अधर्माभिभवत् कृष्ण अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः जायते वर्णशङ्करः संकरो नरकायैव संकरो नरकायैव कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषाम् पतन्ति पितरो ह्येषाम् लुप्तपिण्डोदकक्रियाः लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानाम् दोषैरेतैर्कुलघ्नानाम् वर्णसङ्करकारकैः वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् उत्सन्नकुलधर्माणाम् मनुष्याणां जनार्दन मनुष्याणां जनार्दन नरके नियतं वासः नरके नियतं वासः भवतीत्यनुशुश्रुम भवतीत्यनुशुश्रुम अहो बत महत्पापम् अतो बत महत्पापम् कर्तुं व्यवसिता वयम् कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् तन्मे क्षेमतरं भवेत्। सञ्जय उवाच सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् रथोपस्थ उपाविशत्
विसृज्य सशरं चापं विसृज्य शशरं चापम् शोकसंविघ्नमानसः शोकसंविघ्नमानसः ॐ तत्सत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु। कृष्णार्पणमस्तु। सर्वेषां नमस्कारः। अद्य वयं चित् चन प्रयोगविषये ज्ञानं प्राप्नुमः। अत्र पाठस्य संख्या 12, पुस्तके पुटसंख्या 77 77। अत्र कृपया पुस्तकं स्वीकुर्वन्तु। वयं पाठम् अनन्तरं पठामः। आरम्भे अभ्यासं कुर्मः। अत्र अवधेयम् इति अस्ति। पुटसंख्या 78 78। किम् इति शब्दः प्रश्नार्थकः। तस्य रूपैः सह चित् चन योजनेन अनिश्चितार्थकत्वं सिद्ध्यति। उदाहरणं काचित् गच्छति। अत्र का गच्छति इति निश्चयः नास्ति। कश्चन अभिनयति। कश्चन अभिनयति। अत्र कः अभिनयति इति निश्चयः नास्ति। शिशिरः केनचित् सह क्रीडति। शिशिरः एकः युवकः। अत्र केन सह क्रीडति इति निश्चयः नास्ति। एतादृशः अर्थः अनिश्चितार्थः। निश्चयरीत्या वयं वक्तुं न शक्नुमः। एतत् कुत्र वयं चित् चन वयं चित् वा चन वा समान अर्थे भवति। चित् प्रयोगं करोतु अथवा चन प्रयोगं करोतु, तद् अस्माकं विवक्षा। तर्हि वयं कुत्र योजयामः इत्युक्ते किं शब्दरूपाणां परे योजयामः। अत्र किं शब्दमिति वयं स्वीकुर्मः चेत् तत्र पुल्लिङ्गे अपि रूपाणि भवन्ति, स्त्रीलिङ्गे रूपाणि भवन्ति, नपुंसकलिङ्गे रूपाणि भवन्ति। तदनन्तरमपि कुत्र कुत्र वयं चित् चन योजयामः इति अत्र पुस्तके दत्तमस्ति। तस्मिन् समये तद् वयं पश्यामः। इदानीं किं शब्दस्य पुल्लिङ्गरूपं वयं जानीमः। कः, कौ, के, कं, कौ, कान्, केन, काभ्यां, कैः इति गच्छति। तत्र एकैकस्य रूपस्य परे वयं चित् योजयामः। इदानीं चित् पठामः, तदनन्तरं चित् स्थाने चन योजयतु, तावदेव। समानार्थे भवति। अनन्तरं यदा वयं योजयामः तदा सन्धिकार्यं करणीयम् इति भवति। सन्धिकार्यं भवति। कुत्र सन्धिः भवति, कुत्र सन्धिः न भवति इति वयं कदा जानीमः? यदा वयं सन्धिं पठामः तदा एव। इदानीं वयं सन्धिं न पठितवन्तः, अतः अहम् इदानीं वदामि, भवन्तः स्वीकुर्वन्तु। यत्र विसर्गः भवति तदा इदानीं कः इति अस्ति। कः प्लस् चित्, तत्र एकसन्धिकार्यं भवति। अत्र किं भवति इत्युक्ते विसर्गस्य स्थाने शकारः, शिवशकारः आदेशः भवति। आरम्भे सकारः भवति, सरस्वती सकारः भवति। पुनः सरस्वती सकारस्य स्थाने एतद् तालव्यशकारः
आदेशः भवति। अतः फलितार्थः अत्र विसर्गस्य स्थाने षकारः। अनन्तरं यत्र अनुस्वारः अस्ति इदानीं कम् कः कौ के कम् इति पदं तत्र अनुस्वारः अस्ति। अनुस्वारः यदा कम् प्लश्चित् तत्रापि सन्धिकार्यं भवति। अत्र अनुस्वारः गच्छति, अनुस्वारस्य स्थाने परे विद्यमान वर्गीय व्यञ्जनस्य पञ्चमाक्षरं भवति। इदानीं परे किं भवति? चित् चकारः भवति। अतः चकारस्य च वर्गस्य पञ्चमवर्णः कः? इञ्, मञ्जुला इञ्। अनुस्वार, अनुस्वारस्य स्थाने अत्र किं भवति? इञ् भवति। आदेशः अत्र इञ् इति भवति। अनन्तरं कः कौ के, कौ चित् तत्र सन्धिकार्यं नास्ति, के चित् तत्रापि सन्धिकार्यं नास्ति, कं चित् तत्र पञ्चमा भवति, इञ् भवति अनुस्वारस्य स्थाने। अनन्तरं कौचित्, अनन्तरं कान् भवति। अतः काञ्चित्, यदा कान् परे चित् योजयामः तत्र सन्धिकार्यं भवति। अत्र विषयद्वयं भवति। नकारस्य लोपः भवति, अनन्तरं नकारस्य स्थाने एक अनुस्वारः भवति, तदनन्तरं नकारस्य स्थाने षकारः, शिवषकारः अपि भवति। स्पष्टं? नकारः भवति चेत् नकारः लोपः भवति, नकारस्य स्थाने एक शिवषकारः भवति, इष्यु भवति, तदनन्तरम् एक अनुस्वारः अपि भवति। कांश्चित्, कैश्चित्। अत्र कैश्चित् मध्ये किं भवति? विसर्गः, विसर्गस्य स्थाने किं भवति? इष्, सकार, विसर्गस्य स्थाने आरम्भे सकारः, सकारः पुनः षकारः इति आदेशं प्राप्नोति, षकारः भवति। यावदेव। अन्य सर्वत्र कस्यचित्, कस्मैचित्, अत्र केवलं योजयामः, सन्धिकार्यं नास्ति। कुत्र कुत्र सन्धिकार्यं भवति इत्युक्ते यत्र विसर्गः अस्ति, विसर्गात् परे चित् योजयामः चेत् तत्र सन्धिकार्यं भवति। यत्र अनुस्वारः अस्ति, अनुस्वारात् परे चित् योजयामः चेत् तत्र सन्धिकार्यं भवति। पुनः यत्र नकारः अस्ति, तस्मात् परे चित् योजयामः चेत् तत्र सन्धिकार्यं भवति। अन्यत्र सन्धिकार्यं नास्ति। इदानीं वयं पठामः। अत्र रूपाणि दत्तानि पुस्तके, वयम् एकवारं पठामः। मम सन्देहः यत् इत्युक्ते चित् चन पदयोः मध्ये भेदः नास्ति वा? नास्ति, समानार्थः। समानार्थः। चित् योजयतु अथवा चन योजयतु, द्वयोः मध्ये भेदः नास्ति। अस्तु महोदय, धन्यवादः। इदानीं पुल्लिङ्गरूपाणि, किं शब्दस्य चित् योजयित्वा पुल्लिङ्गरूपाणि वयं पश्यामः। कश्चित्, कौचित्, केचित्, कञ्चित्, कौचित्, कांश्चित्, केनचित्, काभ्याञ्चित्, कैश्चित्, कस्मैचित्, काभ्याञ्चित्, केभ्यश्चित्, कस्माच्चित्, काभ्याञ्चित्, केभ्यश्चित्, कस्यचित्, कयोश्चित्, केषाञ्चित्, कस्मिंश्चित्, कयोश्चित्, केषुचित्। अन्य एक सन्धिकार्यम् अस्ति। अत्र कस्मात् पञ्चमी मध्ये तकारात् परे यदा चकारः भवति, तकारः अपि चकारः भवति। अतः कस्मात्, कस्माच्चित् इति भवति, तकारस्थाने चकारः आदेशः भवति। अनन्तरम् इदानीं पुल्लिङ्गरूपाणि वत् नपुंसकलिङ्गरूपाणि भवन्ति। केवलम् अत्र भेदः प्रथमा विभक्ति द्वितीया विभक्ति मध्ये एव भवति। इदानीं नपुंसकलिङ्गरूपाणि वयं पश्यामः। चित् चन किं शब्दैः सह योजयित्वा, किं के कानि, किं के कानि, किञ्चित्, केचित्, कानिचित्, किञ्चित्, केचित्, कानिचित्, तृतीय आरभ्य
सप्तमी पर्यन्तं समानरूपम् अतः केनचित् काभ्याञ्चित् कैश्चित् कस्मैचित् काभ्याञ्चित् केभ्यश्चित् कस्माच्चित् काभ्याञ्चित् केभ्यश्चित् कस्यचित् कयोश्चित् केषाञ्चित् कस्मिंचित् कयोश्चित् केषुचित् इति नपुंसकलिङ्गरूपाणि भवन्ति। अनन्तरं स्त्रीलिङ्गे स्त्रीलिङ्गे का के काः कां के काः कया काभ्यां काभिः इति भवति। अतः अत्र चित् योजयित्वा पुनः अत्र सन्धिकार्याणि भवन्ति एव यथा मया उक्तं तथा अत्र पठामः। काचित् केचित् काश्चित् काञ्चित् केचित् काश्चित् कयाचित् काभ्याञ्चित् काभिश्चित् कस्यैचित् काभ्याञ्चित् काभ्यश्चित् कस्याश्चित् काभ्याञ्चित् काभ्यश्चित् कस्याञ्चित् कयोश्चित् कासाञ्चित् कस्याञ्चित् कयोश्चित् कासुचित् इति रूपाणि भवन्ति। पुनः पुनः वयं पठामः चेत् सुलभं भवति। किं शब्दस्य पुल्लिङ्गरूपाणि नपुंसकलिङ्गरूपाणि स्त्रीलिङ्गरूपाणि अस्माभिः स्मरणीयानि। तदनन्तरं चित्तिचन वयं योजयामः। यदा चित्तिचन भवति चेत् तत्र सन्धिकार्यं भवति। कीदृशसन्धिकार्यं भवति इति अहम् उक्तवान्। तदनुसृत्य वयं सन्धिकार्यं कुर्मः चेत् अत्र पदं मिलति। अनन्तरं चित् स्थाने चन अपि वयं योजयितुं शक्नुमः। महोदय चित्त स्थाने चन योजयितुं समये किमपि भेदः न आगच्छति किल? समानरूपमेव चन एव भवति किल? कश्चन चन भवति सन्धि मध्ये किमपि भेदः न भेदः न भवति। यत् तत्र कारणं परे चित् भवतु चन भवति चकार एव अस्ति किल? अस्तु अतः समानसन्धिकार्यं भवति। अस्तु चित् चन प्रयोगः प्रश्नार्थक किं शब्दानां रूपैः सह चित् चन योजनेन निश्चयार्थकत्व बोधनं भवति। चित् चन एतयोः अर्थभेदः कोऽपि नास्ति। उदाहरणं कश्चित् युवकः क्रीडति कश्चन युवकः क्रीडति। द्वयोः वाक्ययोः अर्थः समानः। काचित् युवती क्रीडति काचन युवती क्रीडति। द्वयोः वाक्ययोः अर्थः समानाः। पुनः अन्येक उदाहरणं कश्चन बालकः संस्कृतं पठति। सः बालकः कः इति ज्ञानं नास्ति। अतः अत्र अनिश्चयार्थकत्वम् अस्ति इति कारणात् चित् चन प्रयोगः भवति। काचित् बालिका गायति सा बालिका का इति ज्ञानं नास्ति। अतः अत्र अनिश्चयार्थकत्वम् अस्ति इति कारणात् चित् चन प्रयोगः भवति। शिक्षकः केनचित् छात्रेण सह भाषणं करोति। अत्र पश्यतु विशेष्य भावः अस्ति। छात्रेण तृतीया विभक्ति अस्ति इति कारणात् अत्र केनचित् इति भवति। अत्र विशेष्य भावः अस्ति। शिक्षकः केन छात्रेण सह भाषणं करोति इति ज्ञानं नास्ति। अतः अत्र अनिश्चयार्थकत्वम् अस्ति इति कारणात् चित् चन प्रयोगः। एतादृशः अर्थः अनिश्चयार्थः। ईदृश सन्दर्भेषु चित् चन प्रयोगः भवति। अवधेयम् किं शब्दस्य रूपैः सह यथा तथैव कुत्र
कति कदा कुतः कथम् एतैः प्रश्नवाचकैः सह अपि चित्तचन योजयितुं शक्यते। तेषामपि अनिश्चार्थकत्वम् एव। एतत् संस्कृतपुस्तकम् उत्तरभारते कुत्रचित् मिलति। कुत्र मिलति इति वयं न जानीमः, कुत्रचित् मिलति। कुत्र इति अहं न जानामि। मम पुत्री क्रीत्वा मह्यं दत्तवती। आपणे नवनीतं कदाचित् मिलति, सर्वदा न। अद्य वित्तकोशानां विरामदिनं, तथापि कथञ्चित् अहं धनव्यवस्थां करोमि, चिन्ता मास्तु। एकं मित्रं वदति, गतसप्ताहे कतिचित् वेदपण्डिताः मन्दिरे वेदपारायणं कृतवन्तः। कति इति इदानीम् अहं न स्मरामि, अतः कतिचित् प्रयोगः। शब्दः कुतश्चित् श्रूयते। कुतः शब्दः आगच्छति इति भवान् जानाति किम्? कश्चित्, काचित्, किञ्चित् इत्यादयः सर्वेपि विशेषणानि भवन्ति। अतः ते सर्वे विशेष्यस्य लिंगं वचनं विभक्तिं च अनुसरन्ति। उदाहरणं, सः कश्चित् वैद्यः अस्ति, काचित् वैद्या गच्छति। मम स्यूते किञ्चित् वस्तु अस्ति, किं वस्तु इति अहं न जानामि। छात्रान् पाठयति। युवकः केनचित् ज्येष्ठेन सह गच्छति। युवती कयाचित् ज्येष्ठया सह गच्छति। इदानीम् अत्र पश्यतु, अहं वर्णभेदेन अहं सूचितवान्। पुल्लिङ्गवाक्यम् अनन्तरं स्त्रीलिङ्गवाक्यम् अनन्तरं नपुंसकलिङ्गवाक्यमपि। कपिलवर्णः भवति नपुंसकलिङ्गवाक्यम्। माता कस्मैचित् भिक्षुकाय अन्नं ददाति। माता कस्यैचित् भिक्षुक्यै अन्नं ददाति। मम पिता कस्माच्चित् मन्दिरात् प्रतिदिनं प्रसादम् आनयति। भवान् कस्माच्चित् आपणात् लेखनीः क्रीणातु। कस्यचित् बालकस्य माता आगच्छति। कस्याश्चित् युवत्याः जङ्गमदूरवाणी नष्टा। तिरुचीनगरे कस्मिंश्चित् कार्यालये मम मित्रं कार्यं करोति। कस्याञ्चित् वाटिकायां मम पतिः प्रातः भ्रमणं करोति। पर्याप्तम्। अनन्तरं अग्रे पठामः वा? अग्रे महोदय वदतु। द्वितीयाविभक्तिः बहुवचने कांचित्, कां बिन्दुः अस्ति, इष् अस्ति। किमर्थं? पुनः वदामि। यदा नकार कान् प्लस् चित्, नकारात् परे यदा वयं चित् योजयामः, इदानीं किं भवति? नकारात् परे एक वर्गीय व्यञ्जनं चकारः अस्ति। अतः सन्धिकार्यं तत्र भवति। अतः कः आदेशः इत्युक्ते नकारस्य स्थाने आदेशद्वयं भवति। एकः आदेशः अनुस्वारः, अन्य आदेशः शकारः, शिवशकारः। केन कारणेन परे च अस्ति इति कारणात् शिवशकारः भवति। अतः अत्र एकः अनुस्वारः अपि भवति, अनन्तरं शकारः अपि भवति, द्वयमपि भवति। केन कारणेन अनुस्वारः इत्युक्ते
कान् एक अनुनासिक अक्षरम् हम्म, पञ्चम अक्षरम् इति कृत्वा तत्र अनुनासिकत्वम् अस्ति अनुनासिकत्वस्य रक्षणमपि आवश्यकम् इति कारणात् तत्र अनुस्वारः तत् कार्यं करोति स्पष्टम् स्पष्टं महोदय किन्तु यदा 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 केवलम् अनुस्वारः भवति तत्र अनुस्वारः भवति चेत् कीदृशनियमः इत्युक्ते अनुस्वारात् परे किमपि वर्गीयव्यञ्जनं भवति चेत् वर्गीयव्यञ्जनस्य पञ्चमं स्वीकरोति अनुस्वारः अतः एव अनुस्वारः इदानीम् अत्र कञ्चित् मध्ये इञ्जु भवति अनन्तरं तकारात् परे चकारः भवति तकारः चकारः भवति अथवा कस्मात् चित् कस्माच्चित् भवति यदा विसर्गः भवति विसर्गात् परे चित् भवति चेत् विसर्गस्य स्थाने आरम्भे प्रथम स्टेप् सकारः आदेशः भवति पुनः सकारस्य स्थाने शकारः शिवशकारः आदेशः भवति केन कारणेन परे चकारः अस्ति इति कारणात् तालव्ये अस्ति इति कारणात् अतः विसर्गस्य स्थाने शिवशकारः आदेशः भवति स्पष्टं स्पष्टं महोदय धन्यवादः उत्तमम् इदानीं वयम् अग्रे पठामः अवधेयं कश्चित् काचित् किञ्चित् इत्यादयः सर्वेपि विशेषणत्वेन उपयुज्यन्ते अतः ते सर्वे विशेष्यस्य लिंगं वचनं विभक्तिं च अनुसरन्ति सः कश्चित् बालकः पुटसंख्या 79 काचित् महिला गच्छति तत्र किञ्चित् पुस्तकम् अस्ति यः कश्चित् अतिथिः आगतवान् अतिथिः पुल्लिङ्गपदम् इति कारणात् कश्चित् गुरुः कांश्चित् छात्रान् पाठयन् अस्ति वृद्धः केनचित् दण्डेन चलति माता कस्मैचित् भिक्षुकाय भोजनं दत्तवती मम भगिनी कयाचित् सख्या सह महाविद्यालयं गतवती मम भगिनी कयाचित् सख्या सह महाविद्यालयं गतवती कस्माचित् आपणात् वस्तूनि आनीतानि कस्मिंचित् वित्तकोशे सः उद्योगं करोति अनन्तरं अग्रिमपुटे तृतीय अभ्यासः वलयतः पश्यतु वलय संस्कृतपदम् अतः एव वलयल् इति वयं तमिळ् मध्ये वदामः महिलाः धरन्ति वलयतः उचितं शब्दं चित्वा रिक्तस्थानानि पूरयत अत्र कस्मिंचित् कस्मैचित् कश्चित् केषुचित् कश्चन कानिचित् केभ्यश्चित् कञ्चित् कैश्चित् कस्याश्चित् कस्यचित् केचित् केनचित् काश्चन इति पदानि दत्तानि उचितं पदं वयं चित्वा अत्र पूरयामः प्रभुः डैश अपि जनस्य पापं सुकृतं वा नादत्ते एतत् भगवद्गीतातः उद्धृतः अर्थं न अवगच्छामः चेत् चिन्ता मास्तु अत्र पठतु अत्र प्रभुः इत्युक्ते ईश्वरः जनस्य पापं सुकृतम् इत्युक्ते पुण्यं वा न आदत्ते न स्वीकरोति इति अर्थे भवति अत्र किं भवति भवितुमर्हति कस्यचित् भवितुमर्हति कस्यचित् एव केन कारणेन अत्र विशेषणविशेष्य भावः अस्ति जनस्य पुल्लिङ्गपदम् अतः किं शब्दस्य पुल्लिङ्ग षष्ठी एकवचनरूपम् अनन्तरं चित् योजयतु कस्यचित् उत्तमं तृतीय डाश् जनाः फलाकाङ्क्षया कर्माणि कुर्वन्ति पुनः वदतु केचित् जनाः कारणं जनाः अत्र विशेष्यं केचित् एकविशेषणमेव जनाः बहुवचनं
पुल्लिङ्गे अतः पुल्लिङ्गे किं शब्दस्य बहुवचनं के चित् योजयतु अत्र किमपि सन्धिकार्यं न भवति अतः केचित् जनाः उत्तमं महोदय सेकेंड वन कल्याणकृत अत्र अत्र कः भवति भवितुमर्हति कल्याणकृत दुर्गतिं न गच्छति काञ्चित् काञ्चित् भवितुमर्हति वा कुत्र एतत् अन्वेति कल्याणकृत अत्र विशेष्यं किं भवितुमर्हति दुर्गतिं तत्र दुर्गतिं वा अथवा कल्याणकृत् वा कल्याणकृत् दुर्गतिं न गच्छति इदानीं कः कल्याणकृत् इति वयं न जानीमः अतः कल्याणकृत् मध्ये एव योजनीयं किल किन्तु अहमपि कल्याणकृत् अन्ये बहवः कल्याणकृत् पुरुषाः सन्ति किल कल्याणकृत कश्चित् तथा कश्चित् कल्याणकृत् कश्चित् कल्याणकृत् दुर्गतिं न गच्छति अतः तत्र कश्चित् शुद्धम् किन्तु कश्चित् अत्र परे भवति खलु अरे अरे विशेष्य मध्ये परे भवतु पूर्वं भवतु अत्र संस्कृत सिंटैक्स आंग्ल सिंटैक्स इव नास्ति आंग्ल सिंटैक्स पोजिशन ओरिएंटेड संस्कृत सिंटैक्स नॉन पोजिशन ओरिएंटेड अस्तु महोदय धन्यवादः रामः रावणं मारितवान् रावणं रामः मारितवान् मारितवान् रामः रावणं किमपि पदत्रयम् अस्ति यत्र कुत्रापि स्थापयतु अर्थभेदः भवति वा अतः संस्कृतं नॉन पोजिशनल सिंटैक्स आंग्लं पोजिशन ओरिएंटेड इदानीं कैट किल्ड रैट पदत्रयम् अस्ति कैट किल्ड रैट परिवर्तनं करोतु रैट किल्ड कैट संभवति वा न भवति अतः पोजिशन ओरिएंटेड अत्र मार्जारः मूषकं मारयति मूषकं मार्जारः मारयति मारयति मार्जारः मूषकं किमपि भवतु कुत्र अर्थभेदः न भवति इदानीं वदतु जी अस्तु महोदय किन्तु विशेष्यं परं भवति विशेषणं पूर्वं भवति खलु इति कुत्र उक्तमस्ति अस्तु धन्यवादः तादृशं एक विशेष्यं विशेषणम् एकम् अनुसृत्य लिङ्गः भवति वचनं भवति इति उक्तमस्ति विशेषणं पूर्वं भवितव्यं विशेष्यं परे भवितव्यम् इति यत्र कुत्रापि उक्तं वा नास्ति तादृश नियमः नास्ति धन्यवादः अस्तु महोदय धन्यवादः इदानीं षष्ठ भवतः डैश अपि कर्मणि संगः मास्तु कस्मिंचित् कस्मिंचित् शुद्धं कारणं कर्मणि सप्तमी एकवचने अस्ति कर्मणि सप्तमी नपुंसकलिङ्गपदम् अवगतम् नपुंसकलिङ्गे किं शब्दस्य सप्तमी एकवचन रूपं स्वीकरोतु चित् योजयतु स्पष्टम् अत्र कस्मिन् इति भवति अत्र नकारः अस्ति इति कारणात् अत्र आदेशद्वयं भवति एक अनुस्वारः भवति अनन्तरं नकारस्य स्थाने षकारः भवति अतः कस्मिंचित् अपि कर्मणि संगः मास्तु अष्ट आत्मा न डैश हन्ति तथा न डैश आत्मा हन्यते आत्मा न कञ्चित् हन्ति न वा केनचित् हन्यते पुनः वदतु आत्मा न कञ्चित् हन्ति न वा कञ्चित् एकनिमिषं किञ्चित् आत्मा न कञ्चित् हन्ति अनन्तरं न वा केनचित् हन्यते तथा न केनचित् आत्मा हन्यते शुद्धम् उत्तमम् अर्जुनः भगवतः डैश विभूतिः श्रुतवान् वदति वा कोऽपि प्रयत्नं करोतु शुद्धं भवति चिन्ता मास्तु तत्र किं भवितुम् अर्हति अर्जुनः भगवतः काश्चित् विभूतिः श्रुतवान् उत्तमं काश्चित् काः विभूतिः स्त्रीलिङ्गपदं
अत्र द्वितीयविभक्ति मध्ये अस्ति अतः काः चित् योजयति चेत् अत्र सन्धिकार्यम् अस्ति काश्चित् अर्जुनः भगवतः काश्चित् विभूतिः श्रुतवान् धीराः डाश् कर्मणः न व्यतिचलन्ति इत्युक्ते ट्रान्स्ग्रेस् न कुर्वन्ति इत्यर्थे भवति इदानीं कोऽपि वदति वा 12 धीराः कर्मणः षष्ठी इति स्वीकुर्मः चेत् किं भवति कर्मणः पञ्चमी वा कस्यचित् भवति खलु षष्ठी इत्युक्ते कस्यचित् षष्ठी इत्युक्ते कस्यचित् अतः सामान्यतया षष्ठी एव युज्यते धीराः कस्यचित् कर्मणः न व्यतिचलन्ति अस्तु एते सुभाषिते उच्चैः पठत न कश्चित् कस्यचित् मित्रं न कश्चित् कस्यचित् रिपुः कारणेन हि जायन्ते मित्राणि रिपवस्तथा अत्र कस्यचित् मित्रं सन्धिकारणात् नकारः आगतः मित्रं परे मकारः परे अस्ति इति कारणात् तकारः नकारः जातः सर्वं बहु सन्धिकार्याणि भवन्ति इति कारणात् भवन्तः यथा दत्तमस्ति तथा स्वीकुर्वन्तु न कश्चित् बहु सुलभ एव न कश्चित् कस्यचित् मित्रं न कश्चित् कस्यचित् रिपुः एकः शिशुः भवति अथवा युवकः भवति अथवा एक बालकः भवति चेत् तस्य कः रिपुः भवति रिपुः इति शत्रुः भवति कः मित्रं भवति आरम्भे लिखित्वा आगच्छति वा न कारणेन हि जायन्ते मित्राणि रिपवः रिपुः बहुवचनं रिपवः तथा कारणं भवति अस्माकं व्यवहारः कारणं भवितुमर्हति तस्य व्यवहारः भवितुमर्हति अन्य सन्दर्भवशात् कोऽपि शत्रुः भवति मित्रं भवति इति अत्र उक्तमस्ति सुभाषिते लोके कोऽपि जनः सहजतया अन्यस्य कस्यचित् मित्रं न भवति शत्रुः अपि न भवति किमपि कारणम् अस्ति चेत् एव जनाः मित्राणि शत्रवः वा भवन्ति अस्तु केचित् अज्ञानतः नष्टाः केचिन्नष्टाः प्रमादतः केचित् ज्ञान अवलेपेन केचित् नष्टैः तु नाशिताः अत्र केचित् अज्ञानतः नष्टाः तेषां ज्ञानं नास्ति इति कारणात् ते नष्टाः केचित् नष्टाः प्रमादतः प्रमादः इत्युक्ते अत्र इण्डिफरेन्स् यत् करणीयं तत् न करोति एतत् सर्वं प्रमादः स्लिप् तेन कारणेन ते नष्टाः केचित् ज्ञान अवलेपेन ज्ञानम् अस्ति इति गर्वेण ते नष्टाः भवन्ति केचित् नष्टैः तु नाशिताः ईदृश ये नष्टजनाः नष्टैः केचन जनाः नाशिताः भवन्ति नाशः कुतः आगच्छति इति वयं न जानीमः ईदृश स्वयं अज्ञानकारणात् नाशः भवति अथवा प्रमादकारणात् नाशः भवति गर्वकारणात् नाशः भवति अनन्तरम् अस्माकं सम्पर्के ईदृश नष्टाः भवन्ति इति कारणात् तेन कारणेन वयं नष्टाः भवामः लोके केचन अज्ञानेन नष्टाः भवन्ति अन्ये केचन प्रमादकारणेन नष्टाः भवन्ति पुनः केचन अहं जानामि इति गर्वेण नष्टाः भवन्ति एवं नष्टाः जनाः अन्यान् कांश्चित् नाशयन्ति अपि अतः ते एतैः नाशिताः भवन्ति अग्रिमपुट 81 आचार्य अवलेपनम् इत्युक्ते लेपनम् अवलेपनम् इत्युक्ते तादृश गर्वेण आच्छादितं गर्वयुक्तः इति अर्थे भवति प्रश्नम् यस्य गर्वः धन्यवादः अवधेयम् चित् चन एतयोः अर्थभेदः कोऽपि नास्ति
कश्चित् कश्चन एतयोः अर्थः समानः एवम् इतरत्र अपि इतरत्र एक अव्ययम् इत्युक्ते एल्स्वेर् आपणतः कानिचित् पत्राणि आनयामि आपणतः कानिचन पत्राणि आनयामि केषुचित् नगरेषु जलाभावः अस्ति केषुचन नगरेषु जलाभावः अस्ति केषुचित् केषुचन परिश्रमिणः केचित् एव उत्तीर्णाः भवन्ति परिश्रमिणः केचन एव उत्तीर्णाः भवन्ति कोष्ठकस्य साहाय्येन यथोदाहरणं वाक्यानि योजयेत अतः स्तम्भे अस्ति कासाञ्चित् कस्याञ्चित् कानिचित् कश्चित् कासुचित् केचित् केचन केषुचित् केनचित् अत्र वृत्ताः महोदय अत्र परिश्रमिण पञ्चमी विभक्ति मध्ये भवति खलु कुत्र परिश्रमिणः केचित् किमर्थं पञ्चमी विभक्ति परिश्रमी परिश्रमिणौ परिश्रमिणः अस्तु महोदय केचन परिश्रमिणः उत्तीर्णाः भवन्ति अत्र भवन्ति अपि सूचयति किल तद् बहुवचने अस्ति इति अस्तु धन्यवादः आचार्य इतरत्र पदच्छेदः किम् सर्व अव्ययं तस्य पदच्छेदः न भवति इतरत्र इति एकः अव्ययम् अस्तु अस्तु धन्यवादः पुनः द्वितीयस्तम्भे पंडिताः गीताख्यानं कुर्वन्ति मार्गेण मनोनिग्रहः करणीयः अध्यायेषु अधिकाः श्लोकाः सन्ति यतिः भगवन्तं प्राप्नोति भीताः प्राञ्जलयः गृह्णन्ति गृह्णन्ति इत्युक्ते चाण्टिङ्ग् कुर्वन्ति इति अर्थे गृह्णन्ति गीतासु भगवद्गीता प्रसिद्धा प्रकृतिस्थानि कारणानि सर्वान् चालयन्ति कथायां गीता महात्म्यं पठितवान् प्रकृतीनां परिष्कारः अशक्यः इदानीं योजनीयं कुत्र किं योजयामः इति पश्यामः चेत् कासाञ्चित् वदतु अत्र कासाञ्चित् प्रकृतीनां परिष्कारः अशक्यः सम्यक् उत्तमं कस्याञ्चित् कस्याञ्चित् कथायां गीतामाहात्म्यं पठितवान् बहु उत्तमम् उत्तमम् इदानीं भवतः सर्वे अवगतवन्तः महान् सन्तोषः अनन्तरं तृतीयः कानिचित् कानिचित् प्रकृतिस्थानि कारणानि सर्वान् चालयन्ति बहु उत्तमं कश्चित् कश्चित् यतिः भगवन्तं प्राप्नोति उत्तमं कश्चित् यतिः भगवन्तं प्राप्नोति कासुचित् कासुचित् गीतासु भगवद्गीता प्रसिद्धा बहु उत्तमम् अनन्तरं केचित् केचित् भीताः प्राञ्जल्यं गृह्णन्ति केचित् भीताः प्राञ्जलयः गृह्णन्ति यदा भीतिः भवति किं करोति वदतु हे ईश्वर ईश्वर अय्यप्प अय्यप्प राम कृष्ण इति करोति किल तदेव प्राञ्जलि प्राञ्जल्यः एतत् सर्वं कृत्वा इदानीं भीतिः भवति किमपि अत्र दुर्घटना अभवत् किमपि अग्निः भूकम्पः किमपि भवति चेत् किं भवति विषयमेव ईश्वरं प्रार्थयन्तः सन्ति इति चाण्टिङ्ग् महादेव महादेव ईश्वर ईश्वर नारायण नारायण किमपि कुर्वन्ति इति धन्यवादः भीताः प्राञ्जलयः इत्युक्ते प्राञ्जलि एतेव प्राञ्जलि
अनन्तरं तत्र केचन इदानीं सप्त केचन केषुचित् अध्यायेषु अधिकाः श्लोकाः सन्ति। उत्तमं। मध्ये एक केचन तत्र दत्तमस्ति किल, केचन पण्डिताः गीता व्याख्यानं कुर्वन्ति इति अत्र अभ्यासे दत्तमस्ति। अनन्तरं केनचित् मार्गेण मनोनिग्रहः करणीयः। बहु उत्तमम्। अवधेयं किं शब्दस्य रूपैः सह यथा तथैव कुत्र कति कदा कुतः कथम् इत्येतैः प्रश्नवाचकैः सह अपि चित् चन योजयितुं शक्यते। तेषामपि अनिश्चयार्थकत्वम् एव। यथा सः जङ्गमदूरवाणीं कुत्रचित् पातितवान्। इदानीम् एका भगिनी सन्देहं पृष्टवती। इदानीं पृच्छतु, कः सन्देहः एतस्मिन् वाक्ये अथवा भवत्याः सन्देहनिवारणम् अहं करोमि। इदानीं वदतु। कुत्रचित् प्रयोगं अस्ति चेत् लिङ्गभेदं न जानाति। आम्, कुत्र एक अव्ययं किल। ओ अव्ययम्, ओके ओके, अस्तु अस्तु अस्तु। ओ पञ्चककार अन्ते सर्वे पश्यतु। एकनिमिषं शृणोतु। बालकः कुत्र अस्ति, बालिका कुत्र अस्ति, कदा वाहनं कुत्र अस्ति, कुतः, सर्वे अव्यय। एकैकपदम् अहं सर्वे इति किं किं भवति योजयति इति अहं न जानामि। इदानीं कुत्र एक अव्ययं, कुत्र किं सूचयति इत्युक्ते सप्तमी सूचयति। कुत्र पठति, कुत्र अस्ति, कुत्र इति यदा प्रयोगः भवति तदा सप्तमी अर्थे कुत्र भवति, कुतः पञ्चमी अर्थे कुतः भवति। ओके, कदापि सप्तमी, कदापि सप्तमी तद् कालाधिकरणे भवति, कुत्र सप्तमी देशाधिकरणे भवति। यदा वयम् अधिकरणं जानीमः तदा एतत् सर्वं वयं पठामः। अस्तु महोदय, धन्यवादः महोदय। अस्तु अस्तु। अनन्तरम् आत्मा कदाचित् आचार्य पातितवान् किं प्रत्ययः? अरे पतितवान्, निच् पातितवान्, पतितवान्, बालकः पतितवान्, बालकः अन्य बालकं पातितवान्, सः पतितवान् इति कारणात् तस्य मित्रमपि पातितवान्। तद् निच्, निज्जन्तं, निच् निच् इति वदामः। निच् निच् प्रत्यय। अस्तु, धन्यवादः। आत्मा कदाचित् न जायते न म्रियते। पश्यतु, सर्वम् अत्र भगवद्गीतातः उद्धृतवाक्यानि। जीवने कष्टानि भवन्त्येव, कथञ्चित् स्वकार्यं समाजकार्यं च साधनीयम्। सर्वस्यापि कतिचित् जन्मानि भवन्ति, कुतश्चित् वार्ता श्रुता मया, कुतः इति न स्मरामि। अस्ति वा? अनन्तरं कोष्टकस्य साहाय्येन यथोदाहरणम् अनेकानि वाक्यानि रचयत। भवन्तः एतत् सर्वं कर्तुं शक्नुवन्ति एव। अत्र पश्यामः चेत् उमा अहम् इति दत्तमस्ति। अनन्तरं कश्चित्, कश्चन, काश्चित्, काश्चन, कानिचित्, कानिचन, काञ्चित्, काञ्चन, किञ्चित्, किञ्चन, काञ्चित्, काञ्चन इति दत्तमस्ति। अत्र किमपि वयं स्वीकर्तुं शक्नुमः। अनन्तरम् अत्र अन्यपदानि सन्ति, पुस्तकानि, ग्रन्थानि, पत्रिकाः, श्लोकं, कवितां, काव्यम्। अनन्तरम् अत्र पुनः अत्र अपठत् अपठं, केन कारणेन अपठत्? उमा भवति चेत् अपठत् भवति, अहं भवति चेत् अपठं भवति। पदानि चित्वा एकवाक्यरचनां कुर्मः, पदानि चित्वा। उदाहरणार्थम् एकमेव अहं वदामि। उमा कञ्चित् श्लोकम् अपठत्। कं श्लोकम्? अतः कञ्चित् श्लोकम् अपठत्। स्पष्टं वा? अन्य कोऽपि प्रयत्नं करोति वा? काश्चित्? उमा एव स्वीकरोतु। उमा काश्चित् पत्रिकाः अपठत्।
काश्चित् पत्रिकाः बहु उत्तमम् अनन्तरं कानिचित् इदानीम् अहं स्वीकरोतु अहं कानिचित् पुस्तकानि अपठम् पुस्तकानि अपठम् अहं कानिचित् पुस्तकानि अपठम् उत्तममेव काञ्चित् कां कविताम् अतः उमा काञ्चित् कविताम् अपठत् उत्तमम् अनन्तरं किञ्चित् अहं किञ्चित् काव्यम् अपठम् अहं किञ्चित् काव्यम् अपठं बहु उत्तमम् अनन्तरं काञ्चित् अहं काञ्चित् ग्रन्थान् अपठम् अहं काञ्चित् ग्रन्थान् अपठम् यदा नकारस्य स्थाने अत्र आदेशद्वयं भवति अनुस्वारः अपि भवति अनन्तरं षकारः अपि भवति अस्तु तत् संख्याकं गीताश्लोकं परिशील्य रिक्तस्थानम् उचितैः चित्तचन प्रत्यययुक्तशब्दैः पूरयत एतत् सर्वम् अस्मिन् पुस्तके अस्ति अत्र श्लोकस्य संख्या अपि दत्ता अस्ति भवन्तः पठित्वा अत्र पूरयन्तु अत्र कश्चित् कश्चित् कस्यचित् सर्वम् अत्र साक्षात् मुद्रणमस्ति तथैव अत्र भवन्तः पूरयन्तु गृहपाठः अत्र बोधनविषये किमपि नास्ति अनन्तरं सप्तम अत्र किं शब्दानां चित्तचन प्रयोगमध्ये ते विशेषणभाववत् भवति वा तत्र लिङ्गम् अस्तु महोदय आम् आवरणे विद्यमानेषु रूपेषु उचितेन रूपेण रिक्तस्थानं पूरयत केचन छात्राः सर्वदा जल्पन्ति शीघ्रं गच्छ डैश आपणात् पुस्तकम् आनय कोऽपि वदति वा कस्माच्चित् उत्तमं डैश विद्यालयेषु चतुराः बालाः पठन्ति केषुचित् विद्यालयेषु प्रधानमन्त्री डैश मन्त्रिभिः सह समालोचयति कैश्चित् मन्त्रिभिः सह अनन्तरं राष्ट्राध्यक्षः डैश क्रीडकाय पारितोषिकं प्रददाति कस्मैचित् क्रीडकाय कस्मैचित् क्रीडकाय अहं डैश नर्तकीः अभिनन्दामि काश्चित् नर्तकीः अभिनन्दामि बहु उत्तमम् अष्ट चित्तचन उपयुज्य कृतानि वाक्यानि परिशीलयत इदानीं अहं पठामि पश्यामः अर्जुनः काञ्चित् अनिर्वचनीयां भीतिम् अवाप्तवान् अर्जुनः कृष्णं कांश्चन प्रश्नान् पृष्टवान् किञ्चिदपि कार्यं करोमि इति तत्त्ववित् न मन्यते केनचित् प्रकारेण कृष्णः अर्जुनं युद्धे प्रेरितवान् महोदय अवाप्तवान् इत्युक्ते किं प्राप्तवान् अनन्तरं केनचित् प्रकारेण कृष्णः अर्जुनं युद्धे प्रेरितवान् परमेश्वरः न कस्यचित् जीवस्य पापम् आदत्ते आदत्ते इत्युक्ते न स्वीकरोति इत्यर्थे दत्ते आदत्ते गच्छति आगच्छति तादृशं परमात्मा केषाञ्चन जनानां ज्ञानं प्रकाशयति तत्त्वज्ञानं विना कस्यचिदपि जनस्य मुक्तिः न भवति चतुर्विधेषु भक्तेषु केचन आर्ताः जिज्ञासवः केचन अर्थार्थिनः केचन ज्ञानिनः च चतुर्विधेषु भक्तेषु भक्ताः भवन्ति अत्र जिज्ञासवः ज्ञातुम् इच्छवः जिज्ञासवः ज्ञातुम् इच्छा जिज्ञासा आर्ताः पीडिताः कष्टम् अनुभवन्ति ते अर्थार्थिनः आवश्यकं धनम् आवश्यकं गृहम् आवश्यकं केचन ज्ञानिनः ज्ञानार्थं केचन ज्ञानिनः तादृशाः भक्ताः भवन्ति
सहस्रेषु मनुष्येषु कश्चित् जनः एव सिद्धये यतते सिद्ध्यर्थं यतते कश्चित् कल्याणकृत् कश्चित् दुर्गतिं न गच्छति कश्चित् कल्याणकृत् दुर्गतिं न गच्छति अत्र किमपि सन्देहः अस्ति वा दुर्गति विषये किं पृच्छवती दुर्गति स्त्रीलिङ्गपदं किल महोदय आम् कथं कश्चित् कश्चित् कल्याणकृत् पुल्लिङ्गपदम् ओ कोऽपि कल्याणकृत् दुर्गतिं न गच्छति इति अर्थे भवति अवाप्तवान् इति पदस्य अर्थः भवान् उक्तवान् पुनः एकवारं कृपया वदतु महोदय अर्जुनः काञ्चित् अनिर्वचनीयां भीतिम् अवाप्तवान् प्राप्तवान् सः भीतिं प्राप्तवान् अस्तु महोदय अनन्तरम् अस्तु अग्रे गच्छामः वा इतोपि किमपि सन्देहः अस्ति वा पृच्छन्तु सन्देहः अस्ति चेत् इदानीं पृच्छन्तु अस्तु एतानि सुभाषितानि उच्चैः पठत पर्यन्तो लभ्यते भूमेः समुद्रस्य गिरेरपि न कथञ्चित् महीपस्य चित्तान्तः केनचित् क्वचित् पर्यन्तः इदानीं रैल्यानं नैदेहली रैल्यानं दिल्ली पर्यन्तं गच्छति कियत् पर्यन्तं पर्यन्तं वयं जानीमः मापनं भवति भूमेः इतः अमेरिका कियत् दूरे अस्ति इति वयं ज्ञातुं शक्नुमः पर्यन्तः लभ्यते भूमेः समुद्रस्य गिरे अपि समुद्रे कियत् पसिफिक् तस्य गहना कियत् इति वयं ज्ञातुं शक्नुमः न कथञ्चित् महीपस्य महीपः इत्युक्ते नृपः महाराजस्य चित्तान्तः केनचित् कोऽपि ज्ञातुं न शक्नोति सः किं चिन्तयति महाराजः किं चिन्तयति केनचित् क्वचित् क्वचित् इत्युक्ते कुत्रचित् क्वचित् इत्युक्ते कुत्रचित् इदानीं यदा शिशुः जन्म प्राप्नोति प्रथमं संस्कृतमेव वदति किमपि क्वा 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 इति शब्दं करोति क्वा इत्युक्ते कुत्र कुत्र पूर्वं शिशुः मातुः योनिमध्ये आसीत् इदानीं बहिः आगतवान् सः न जानाति सर्वं नूतनम् अतः कुत्र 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 इति सः रोदनं करोति यदा माता तं शिशुं स्वीकृत्य तस्याः वक्षस्थले स्थापयति तदा सः सुखं प्राप्नोति इदानीं अहं कुत्र अस्मि इति सः जानाति अतः क्वा क्वा इति शब्दं करोति इत्युक्ते क्वा एव कुत्र कुत्रचित् न मिलति इति अर्थे भवति क्वचित् इत्युक्ते भूमेः सीमा का इति द्रष्टुं शक्यते समुद्रस्य पर्वतस्य वा अपि सीमा ज्ञातुं शक्यते परन्तु राज्ञः अधिकारे स्थितस्य मनसि किम् अस्ति इति केनापि कथमपि ज्ञातुं नैव शक्यते मिथ्यारूपं न सन्दर्श्यं केनचित् कर्हिचित् क्वचित् यथा अर्थे अवगते सद्यो दुर्गतिस्तस्य जायते मिथ्यारूपम् एतद् वास्तविकरूपं न मिथ्यारूपं न सन्दर्श्यं तादृशं न भवितव्यं तादृशं वयं न प्रकटयामः केनचित् कर्हिचित् क्वचित् क्वचित् वयं जानीमः कुत्रचित् केनचित् वयं जानीमः कर्हिचित् इत्युक्ते कदापि मिथ्या न भवतु मम उपरि एक किमपि सिंहस्य चर्म स्थापयित्वा अहं सिंहवत् व्यवहारं करोमि चेत् अनन्तरं कष्टं भवति एव यथार्थे अवगते यदा वास्तविकरीत्या एषः मनुष्यः इति यदा जनाः जानन्ति तदा सद्यः इति इन्स्टण्ट्लि तत्क्षणे एव दुर्गतिस्तस्य जायते अतः अहं सामान्यः भवति चेत् अहं सामान्यः इति एव मम व्यवहारः भवतु केनापि जनेन कदापि कुत्रापि च स्वीयं रूपम् आच्छाद्य इति कवर् कृत्वा मिथ्यारूपं न दर्शनीयम्
यतः यदा तत् मिथ्यारूपम् अन्यैः अवगतं भवति तदा अस्य दुर्गतिः एव भवति। अनन्तरं न कश्चिदपि जानाति किं कस्य श्वो भविष्यति। अतः श्वकरणीयानि कुर्यात् अद्यैव बुद्धिमान्। न कश्चिदपि जानाति किं कस्य श्वो भविष्यति। बहु सुलभमेव। श्वः किं भविष्यति इति कोऽपि न जानाति। अतः श्वः करणीयानि कार्याणि बुद्धिमान् अद्यैव कुर्यात्। कस्यापि जनस्य श्वः किं भविष्यति इति कोऽपि न जानाति। अतः बुद्धिमान् जनः श्वः करणीयानि कार्याणि अद्यैव कृत्वा समापयेत्। कश्चित् एकः आगतवान् अतः किञ्चित् समयं तिष्ठतु। शुद्धं वा? समयं कञ्चित्। समयः पुल्लिङ्गपदं किल? समयः कञ्चित् समयं तिष्ठन्तु। अस्तु महोदय, मिथ्यारूपं न सन्दर्श्यं स्पष्टं न। अरे मिथ्यारूपम् इत्युक्ते कपटरूपम् अन्यरूपं। मिथ्या इत्युक्ते किं यत् वास्तविकं नास्ति तदेव मिथ्या किल? अस्तु महोदय। अहं धीरः नास्मि, अहं धीरः इति प्रदर्शयामि चेत्, अहं पण्डितः नास्मि, अहं पण्डितः इति प्रदर्शयामि चेत्, अहं व्याघ्रः नास्मि, व्याघ्रः इति प्रदर्शयामि चेत्। अस्तु। सत्यरूपम् आपोजिट् मिथ्यारूपम्। आम् आम् आम्, सत्यरूपं विपरीतं मिथ्यारूपं। संदर्श्येन न दर्शयति चेत् कष्टं भवति। दर्शनमेव संदर्श्य। आं महोदय, धन्यवादः। इदानीम् अवगतं? वास्तविकरीत्या भवतु इति अर्थे अत्र सुभाषितम् अस्ति। अन्यरीत्या इदानीं ये चीट् कुर्वन्ति ते तादृशमेव कुर्वन्ति किल? अहं वित्तकोश मैनेजर् इति उक्त्वा आगत्य धनं स्वीकृत्य गच्छति। यदा सः वित्तकोश मैनेजर् नास्ति इति अवगतं भवति तदा सः कारागृहं गच्छति किल? आं महोदय, धन्यवादः। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। भगवद्गीतातः। अत्र न जायते न म्रियते कदाचित्। न अयं परमात्मा अथवा अयं जीवात्मा न जायते। जन्म इति नास्ति, तस्य मरणम् इति नास्ति, कदाचित्। अनन्तरम् अयं भूत्वा भविता वा न भूयः। इदानीम् आसीत्, इतः अस्ति अथवा नास्ति, इतः परं न भवति न भविष्यति, किमपि स्थितिः नास्ति। न भूयः, पुनः इति अर्थे भूयः। भविता भविता भूधातोः लुट्। लुट् इत्युक्ते भविष्यत्काल एव। एक अन्य भविष्यत्कालद्वयं भवति। यथा लुट् लिट्। लिट् वयं जानीमः, लुट् भविता। पूर्वं वा परे वा अद्य वा अस्ति अथवा आसीत् न आसीत् न भविष्यति इति व्यवहारः एव नास्ति। कारणम् अजः आत्मा, अजः जन्मरहितः। जन्म भवति चेदेव सर्वं भवति। नित्यः सर्वदा अस्ति, शाश्वतः तदेव सर्वदा अस्ति। अयं पुराणः, बहु पुराणः अस्ति। न हन्यते, कः न हन्यते? आत्मा न हन्यते हन्यमाने शरीरे। किम् अन्यमानं? शरीरम् अन्यमानं। हन्यमाने शरीरे, मरणयोग्य शरीरे आत्मा यः अस्ति सः न हन्यते, तस्य मरणं न भवति इति अत्र भगवान् श्रीकृष्णः वदति। अनन्तरं नादत्ते कस्यचित् पापं नश्चैव सुकृतं विभुः अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः। जन्तवः इत्युक्ते
मनुष्यः अपि एकः जन्तुः एव, जन्तवः। अतः न आदत्ते, आदत्ते, दत्ते आदत्ते, आदत्ते दत्ते इति दानं करोति, ददाति, आदत्ते इति स्वीकरोति, न आदत्ते न स्वीकरोति। कस्यचित् पापं कः न स्वीकरोति? विभुः, विभुः इत्युक्ते परमेश्वरः। परमेश्वरः कस्यचित् पापं न आदत्ते, न स्वीकरोति। पुनः न चैव सुकृतम् आदत्ते, सुकृतम् इत्युक्ते पुण्यं। परमेश्वरः अस्माकं पुण्यं न स्वीकरोति, अस्माकं पापमपि न स्वीकरोति। अज्ञानेन आवृतं ज्ञानम्, अस्माकं ज्ञानं केन आच्छादितम्? अज्ञानेन आच्छादितम्। अतः तेन मुह्यन्ति जन्तवः, अतः अस्माकं मोहः भवति, सत्यदर्शनं न भवति, ईश्वरदर्शनं न भवति, तत्त्वज्ञानं न भवति। स्पष्टम्? अस्तु, सूक्तिः। असतां संगदोषेण साधवो यान्ति विक्रियाम्। विक्रिया, क्रिया, विक्रिया, विक्रिया इत्युक्ते परिष्कारः, चेञ्ज्। असतां संगदोषेण सत् जनाः अपि असत् भवन्ति, कारणम् असतां संगदोषेण साधवः अपि यान्ति विक्रियां, तेषां मनसि परिवर्तनं भवति। एकः उत्तमः दुष्टस्य सकाशात् तस्य व्यवहारे परिवर्तनं भवति, एकः उत्तमः अनुत्तमः भवति। अतः दूरे तिष्ठतु इति अत्र सूक्तिमध्ये उक्तमस्ति। चाटुश्लोकः। आचार्य, यान्ति इत्युक्ते भवति वा? यान्ति, यानं, प्रयाणं, गत्यर्थे भवति यान्ति, गत्यर्थवाचकं। साधवः यान्ति, तत्र तत्र गच्छति इत्युक्ते सः अपि भवति इति अर्थे भवति। भवति। एकः साधुः अपि किं भवति? एकः दुष्टः भवति, सज्जनः दुर्जनः भवति, कारणं दुर्जनस्य सकाशात्, सङ्गात्। अस्तु, धन्यवादः। चाटुश्लोकः। अद्य अष्टमीति नवमीति चतुर्दशीति ज्योतिष्यवाचा उपवसन्ति भक्त्या अहो श्रुतेः तत्त्वमसि इति वाक्यं न विश्वसन्ति इति अद्भुतम् एव एतद्। अत्र किम् उक्तमस्ति चाटुश्लोके? एतत् पसल् न, चाटुश्लोकः। अतः जनाः किं कुर्वन्ति? अद्य अष्टमी, अतः अहम् उपवासं करोमि, अद्य नवमी, अतः अहं किमपि करोमि, चतुर्दशी, अतः अहं किमपि पूजां करोमि इति ज्योतिष्यवाचा, ज्योतिषाणाम् एतत् कथनेन उपवसन्ति, भक्त्या उपवसन्ति, उपवासं कुर्वन्ति। कथम् उपवासं कुर्वन्ति? भक्त्या उपवासं कुर्वन्ति। किन्तु अहो श्रुतेः, अतः अस्माकं श्रुतिः, श्रुतेः वेदवाक्यं तत्त्वमसि, तत्त्वमसि, भवान् एव ईश्वरः, तत्त्वमसि इति वाक्यं न विश्वसन्ति, तस्य उपरि विश्वासः नास्ति। ज्योतिषस्य ज्योतिज्ञस्य वाक्ये किमस्ति? विश्वासः अस्ति, किन्तु वेदवाक्ये विश्वासः नास्ति। अद्भुतम् एतत् इति अत्र चाटुश्लोके उक्तमस्ति। अद्य अष्टमी, अतः भोजनं न क्रियते, अद्य नवमी, अतः उपवासः, चतुर्दशी कारणतः उपवासः क्रियते मया इत्यादीनि वचनानि बहुधा श्रूयन्ते लोके। तादृशेषु दिनेषु उपवासस्य आचरणात् पुण्यम् इति ज्योतिषिकैः यदुक्तं तत्र विश्वसन्तः जनाः एवं व्यवहरन्ति, किन्तु तत्त्वमसि प्रभृतिषु वाक्येषु जनाः विश्वासं न कुर्वन्ति।
बाह्य आचरणे अधिक श्रद्धा तत्त्वे अश्रद्धा च लोकस्य स्वभावः भवति प्रायः ज्योतिषिकः इति एस्ट्रोनमर् अनन्तरम् अत्र बहुधा बहुधा एक अव्ययम् इन् मेनी वेस् बहुधा अत्र किमपि सन्देहः अस्ति वा व्याकरणरीत्या सन्देहः अस्ति चेत् पृच्छतु अतः मम प्रश्नः तु चाटुश्लोकः परीक्षार्थे भवति वा परीक्षे भवति ओ भवति अस्तु महोदय चाटुश्लोकः वा न्यायः वा सर्वं भवति एव सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः